अथ श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धम् अध्यायम् 8। अथ पञ्चमस्कन्धः अष्टमोऽध्यायः। श्रीशुक उवाच। एकदा तु महानद्यां कृताभिषेकनयमिक आवश्यको ब्रह्माक्षरम् अभिगृह्णानो मुहूर्तत्रयम् उदकान्ते उपविवेश। तदा राजन् हरिणीपिपासया जलाशयाभ्यासम् एकैवोपजगाम। तया पेपीयमान उदके तावदेव अविदूरेण नदतो मृगपतेरुन्नादो लोकभयङ्कर उदपतत्। तमुपश्रुत्य सा मृगवधूः प्रकृतिविक्लवा चकितनिरीक्षणा सुतरामपि हरिभयाभिनिवेशव्यग्रहृदया पारिप्लवदृष्टिः अगततृषा भयात् सहसैवोच्छक्राम। तस्या उत्पतन्त्या अन्तर्वत्न्या उरुभय अवगलितो योनिनिर्गतो गर्भः स्रोतसि निपपात। तत् प्रसवोत्सर्पणभयखेदातुरा स्वगणेन वियुज्यमाना कस्यांचिद्दर्यां कृष्णसारसती निपपात अथ च ममार। तं त्वेणकुणकं कृपणं स्रोतसानूह्यमानम् अभिवीक्ष्यापविद्धं बन्धुरिवानुकम्पया राजर्षिः भरत आदाय मृतमातरम् इति आश्रमपदम् अनयत्। तस्य ह वा एणकुणक उच्चैः एतस्मिन् कृतनिज अभिमानस्य अहरहः तत् पोषण पालन लालन प्रीणन अनुध्यानेन आत्मनियमाः सहयमाः पुरुषपरिचर्यादयः एकैकशः कतिपयेनाहर्गणेन वियुज्यमानाः किल सर्वे एवोदवसन्। अहो बतायं हरिणकुणकः कृपण ईश्वररथचरणपरिभ्रमणः अयेण स्वगणसुहृद्बन्धुभ्यः परिवर्जितः शरणं च मोपसादितो मामेव मातापितरौ भ्रातृज्ञातीन् यौथिकांश्चैव उपेयाय नान्यं कञ्चन वेदमयी अतिविस्रब्धः च अत एव मया मत्परायणस्य पोषण पालन प्रीणन लालन मनसूयुना अनुष्ठेयं शरण्य उपेक्षादोषविदुषा। नूनं हि आर्याः साधव उपशमशीलाः कृपणसुहृद एवं विदार्थे स्वार्थानपि गुरुतरानु उपेक्षन्ते इति कृतानुषङ्ग आसन शयनाटन स्थानाशनादिषु सह मृगजहुना स्नेहानुबद्ध हृदय आसीत्। कुशकुसुमसमित् पलाश फलमूल उदकानि आहरिष्यमाणो वृकसालावृकादिभ्यो भयम् आशंसमानो यदा सह हरिणकुणकेन वनं समाविशति। पथिषु च मुग्धभावेन तत्र तत्र विषक्तमति प्रणयभरहृदयः कार्पण्यात् स्कन्धेन उद्वहति। एवमुत्सङ्ग उरसि चाधायोपलालयन् मुदं
परमाम् अवाप। क्रियायां निर्वर्त्यमानायाम् अन्तराले अपि उत्थायोत्थाय यदैनम् अभिचक्षीत तर्हि वावस वर्षपतिः प्रकृतिस्थेन मनसा तस्मा आशिष आशास्ते स्वस्तिस्ताद् वत्सते सर्वत इति। अन्यदा भृशम् उद्विग्नमनाः नष्टद्रविण इव कृपणः स करुणमतितर्षेण हरिणकुणकविरहविह्वलहृदय सन्तापस्तमेवानुशोचन् किल कश्मलमहदभिरम्बित इति होवाच। अपि बत स वै कृपण येण बालको मृतहरिणीसुतोः ममानार्यस्य शठकिरातमतेः अकृतसुकृतस्य कृतविस्रम्भ आत्मप्रत्ययेन तदविगणयन् सुजन इवागमिष्यति। अपि क्षेमेणास्मिन् आश्रम उपवने शर्पाणि चरन्तं देवगुप्तं द्रक्ष्यामि। अपि च न वृकः सालावृकोऽन्यतमो वा नैकचर एकचरो वा भक्षयति। निम्लोचति ह भगवान् सकलजगत्क्षेमोदयः अय्यात्माद्यापि मम न मृगवधून्यास आगच्छति। अपि स्विद् अकृतसुकृतमागत्य मां सुखयिष्यति हरिणराजकुमारो विविधरुचिरदर्शनीय निजमृगदारकविनोदैः असन्तोषं स्वानामपनुदन्। क्ष्वेलिकायां मां मृषा समाधिना आमीलितदृशं प्रेमसंरम्भेण चकितचकितः आगत्य पृषदपरुषविषाण अग्रेण लुठति। आसादितहविषि बर्हिषि दूषिते मयोपालब्धो भीतभीतः सपद्युपरतरास ऋषिकुमारवत् अवहितकरणकलाप आस्ते। किं वा अरे आचरितं तपस्तपस्विन्यानया यदीयमवनिः सविनय कृष्णसारतनय तनुतर सुभग शिवतम अखरखुरपदपङ्क्तिभिः द्रविणविधुरातुरस्य कृपणस्य मम द्रविणपदवीं सूचयन्त्यात्मानं च सर्वतः कृतकौतुकं द्विजानां स्वर्ग अपवर्गकामानां देवयजनं करोति। अपि स्विदसौ भगवान् उडुपतिरेनं मृगपतिभयान् मृतमातरं मृगबालकं स्वाश्रमपरिभ्रष्टम् अनुकम्पया कृपणजनवत्सलः परिपाति। किं वा आत्मजविश्लेषज्वरदवदहनशिखाभिः उपतप्यमानहृदयस्थलनलिनीकं माम् उपसृतमृगीतनयं शिशिरशान्तानुरागगुणितनिजवदनसलिलामृतमयगभस्तिभिः स्वधयतीति च। एवम् अघटमान मनोरथाकुलहृदयो मृगदारकाभासेन स्वारब्धकर्मणा योगारम्भणतो विभ्रंशितः स योगतापसो भगवदाराधनलक्षणाश्च कथमितरथा जात्यन्तर एणकुणके असङ्गः साक्षात् निःश्रेयसप्रतिपक्षतया प्राक्परित्यक्तदुस्त्यज
हृदयाभिजातस्य तस्यैवमन्तराय विहितयोगारम्भणस्य राजर्षेः भरतस्य तावन्मृगार्भकपोषणपालनप्रीणनलालन अनुषङ्गेण अविगणयतः आत्मानमहिरिवाखुबिलं दुरतिक्रमः कालः करालरभस आपद्यत। तदानीम् अपि पार्श्ववर्तिनम् आत्मजमिवानुशोचन्तम् अभिवीक्षमाणो मृग एवाभिनिवेशितमना विसृज्य लोकमिमं सह मृगेण कळेबरं मृतमनु न मृतजन्मानुस्मृतिः इतरवत् मृगशरीरम् अवाप। तत्रापि हवा आत्मनो मृगत्वकारणं भगवदाराधनसमीहानुभावेन अनुस्मृत्य भृशम् अनुतप्यमान आह। अहो कष्टं भ्रष्टोऽहम् आत्मवताम् अनुपथाद्यत् विमुक्तसमस्तसङ्गस्य विविक्तपुण्यारण्य शरणस्य आत्मवत आत्मनि सर्वेषाम् आत्मनां भगवति वासुदेवे तद् अनुश्रवण मनन संकीर्तन आराधन अनुस्मरणाभियोगेन अशून्य सकलयामेन कालेन समावेशितं समाहितं कार्त्स्नेन मनस्तत्तु पुनर्ममाबुधस्यारात् मृगसुतम् अनुपरिसुस्राव। इत्येवं निगूढनिर्वेदो विसृज्य मृगीं मातरं पुनर्भगवत् क्षेत्रम् उपशमशीलमुनिगणदयितं सालग्रामं पुलस्त्य पुलहाश्रमं कालं जरात् प्रत्याजगाम। तस्मिन्नपि कालं प्रतीक्षमाणः सङ्गाच्छ भृशमुद्विग्न आत्मसहचरः शुष्कपर्णतृणविरुधा वर्तमानो मृगत्वनिमित्तावसानमेव गणयन् मृगशरीरं तीर्थोदकक्लिन्नम् उत्ससर्ज। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भरतचरित्र अष्टमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय। राधे राधे।